సంకల్ప ముద్రలో కూర్చోండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని చేయండి. సంకల్ప విధానం తెలియని వారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి. எல்லாரும் சங்கல்ப முத்திரையில உக்காந்துக்கோங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ चतुर्विध फलपुरुषार्थ सिद्ध्यर्थम राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा. सोमानस्वर्जनः पवित्रेण दर्शनिः यप्पो दासपुनातुमा पुनन्तु मा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेद पवित्रवते पवित्रेण पुनाहि मां शुक्रेण देवदीज्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चसि अग्ने विदतमन्तरा
ब्रह्मदेन पुनीमहे भाभ्यां देवसविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वे स्तनुवो वीतपृष्ठाः तया मदन्तस्तधमाद्येषु वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो वातप्राणेन शिरोमयो भोः या वा पृथिवी वै सावयोभिः तावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः अर्षिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणा यप्पावमानिरध्येते ऋषिभिः सम्भतकं रसं सर्वगं सपोतमस्नाते सैदं मातरिश्वना पावमानेर्योध्येते ऋषिभिः सम्भतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकं पावमाने स्वस्य यनेः सुदुघाहि वयस्वतेः ऋषिभिः सम्भृतो रसः ब्रह्मणे सुमृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथमं कामां समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्य यनेः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणे सुमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनुते सदा येन सहस्रधारेण पावमान्यः पुनन्तु मा राजावत्यं पवित्रं शतोद्यामकं हिरण्मयं येन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रसुनीति सहमा पुनातो सोमस्वस्त्या वरुणः समीच्या नमो राजा ब्रह्मणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातो भोर्भुवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नोऽस्तद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः वामनः ते इन्द्रावरुणा इत्यैन्द्रावरुणाः सिद्धिकाकुदिति सिद्धिकाकुदे सिद्धिभ्रष्ट इति सिद्धिभ्रष्टः सिद्धिवसति सिद्धिवसति ते ऐन्द्रावारहस्पत्या इत्यैन्द्रावारहस्पत्याः सिद्धिपादिति सिद्धिपाद सिद्ध्योष्ठ इति सिद्धि ओष्ठः सिद्धिभ्रुरिति सिद्धिभ्रुः ते ऐन्द्रा वैष्णवा इत्यैन्द्रा वैष्णवाः तिस्रः सिद्धाः वसाः वैश्वकर्मण्य इति वैश्वकर्मण्यः तिस्रः धात्रे पुरुषोदरा इति पुरुष उदराः ऐन्द्रापौष्णा इत्यैन्द्रापौष्णाः श्वेतललामा इति श्वेतललामाः तु पराः कर्णाः त्रयः यामाः सौम्याः त्रयः सुतिङ्गाः अग्नये यविष्ठाय त्रयः नकुलाः तिस्रः रोहिणीः त्र्यव्य इति त्र्यव्यहताः वसूनां तिस्रः अरुणाः दित्यौह्यः ताः रुद्राणां सोमैन्द्रा इति सोम ऐन्द्राः बभ्रुललामा इति बभ्रुललामाः तु पराः
शुण्ठाः त्रयः वैष्णवाः अधिलोदकर्णा इत्यधिलोदकर्णाः त्रयः विष्णवे उरुक्रमायेत्युरुक्रमाय लप्सुदिनः त्रयः विष्णवे उरुगायायेत्युरुगायाय पञ्चावीरिति पञ्च अवीः तिस्रः आदित्यानां त्रिवत्सा इति त्रिवत्साः तिस्रः अंगिरसा ऐन्द्रा वैष्णवा इत्यैन्द्रा वैष्णवाः गौरललामा इति गौरललामाः सुपराः इन्द्राय राज्ञे त्रयः सुतिपृष्ठा इति सुतिपृष्ठाः इन्द्रायाधिराजायेत्यधिराजाय त्रयः सितिककुद इति सितिककुदः इन्द्राय स्वराज्ञ इति स्वराज्ञे त्रयः सितिभसद इति सितिभसदः तिस्रः तुर्यौक्यः साध्यानां तिस्रः पट्टौक्यः विश्वेषां देवानाम् आग्नेन्द्राः कृष्णललामा इति कृष्णललामाः तु पराः आदित्यैत्रयः रोहितैता इति रोहिता एताः इन्द्राण्यैत्रयः कृष्णैता इति कृष्णा एताः कुह्वैत्रयः अरुणैता इत्यरुण एताः तिस्रः धेनवः रागायैत्रयः अनड्वाहः शनिवाल्यै आग्ना वैष्णवा इत्याग्ना वैष्णवाः रोहितललामा इति रोहितललामाः तु पराः सौम्याः त्रयः पिशङ्गाः सोमाय राज्ञे त्रयः सारङ्गाः पार्जन्याः नभोरूपा इति नभः रूपाः तिस्रः अजाः मलहाः इन्द्राण्यै तिस्रः मेष्यः आदित्याः द्यावा पृथिव्या इति द्यावा पृथिव्याः मालङ्गाः तु पराः वारुणाः त्रयः कृष्णललामा इति कृष्णललामाः वरुणाय राज्ञे त्रयः रोहितललामा इति रोहितललामाः वरुणाय ऋषादश इति ऋष अदशे त्रयः अरुणललामा इत्यरुणललामाः शिल्पाः त्रयः वैश्वदेवा इति वैश्वदेवाः त्रयः प्रश्नयः सर्वदेवत्या इति सर्वदेवत्याः ऐन्द्रासूरा इत्यैन्द्रा सूराः श्वेतललामा इति श्वेतललामाः तु पराः सोमाय स्वराज्ञे इति स्वराज्ञे अनोवाह विच्चनः बाहौ अनट्बाहौ इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् ओजोदाभ्यामित्योजः ताभ्याम् उष्टारौ इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् बलदाभ्यामिति बल ताभ्याम् शिरवाहामिति शिरवाहौ अवि इति द्वैति धेनो इति भौमे इति दिग्भ्य इति दिग्भ्यः वडवे इति द्वैति धेनो इति भौमे इति वैराजी इति पुरुषी इति द्वैति धेनो इति भौमे इति वायवे आरोहणवाहावित्यारोहणवाहौ अनड्वाहौ वारुणी इति कृष्णे इति वशे इति अराड्यौ दिव्यौ ऋषभौ परिमराविति परिमरौ एकादश प्रातः गव्याः बसवः येति लभ्यन्ते छगलः खल्माषः किगिदिभिः विदिगयः ते त्वाष्ट्राः सौरीः नव श्वेताः वसाः अनुबन्ध्या इत्यनुबन्ध्याः भवन्ति आग्नेयः ऐन्द्राग्न इत्यैन्द्र अग्नः अश्विनः ते विशालयूप इति विशालयूपे येति लभ्यन्ते पिशङ्गाः त्रयः वासन्ताः सारङ्गाः त्रयः ग्रैष्माः प्रशन्तः त्रयः वार्षिकाः प्रश्नयाः त्रयः शारदाः वृष्टिसक्था इति वृष्टिसक्थाः त्रयः हैमन्तिकाः अवलिप्ता इत्यवलिप्ताः त्रयः संशिराः संवत्सराय इति
वत्सरायानि वक्षस इति निवक्षसहायः वै अयथा देवतमित्ययथा देवतम् अग्निं चिनुते एति देवताभ्यः वृश्यते पापीयान् भवति यः यथा देवतमिति यथा देवतम् देवताभ्यः एति वृश्यते वसीयान् भवति आग्नेय्या गायत्र्या प्रथमां चितिम् अभीति मृषेते दृष्टुभा द्वितीयां जगत्या तृतीयाम् अनुष्टुभेत्यनोस्तुभा चतुर्थीं पंक्त्या पंचमीं यथा देवतमिति यथा देवतम् एव अग्निं चिनुते न देवताभ्यः एति वृश्यते वसीयान् भवति इडायै वै एषा विभक्तिरिति विभक्तिः पशवः इडा पशुभिरिति पशुभिः येनं चिनुते यः वै प्रजापतय इति प्रजापतये प्रतिप्रोच्येति प्रतिप्रोच्य अग्निं चिनोति नार्तिं येति ऋच्छति अश्वो अभितः दृष्टेतां कृष्णः उत्तरदैत्युत्तरतः श्वेतः दक्षिणः तौ आलभ्येत्य आलभ्य इष्टकाः एतत् वै प्रजापतेरिति प्रजापतेः रूपं प्राजापत्यैति प्राजापत्यः स्वः साक्षादिति साक्षात् एव प्रजापतय इति प्रजापतये प्रतिप्रोच्येति प्रतिप्रोच्य अग्निं चिनोति न आर्तिं येति ऋच्छति एतत् वै अह्नः रूपं यत् श्वेतः स्वः रात्र्यै कृष्णः एतत् अह्नः रूपं यत् इष्टकाः रात्र्यै पुरुषम् इष्टकाः उपधास्यन्नित्युपधास्यन् श्वेतम् अश्वम् अभीति मृषेते पुरुषम् उपधास्यन्नित्युपधास्यन् कृष्णम् अहोरात्राभ्यामितः रात्राभ्यामेव एनं चिनुते हिरण्यपात्रमिति हिरण्यपात्रं मधोः पूर्णं ददाति मधव्यः सारीति शौर्या चित्रवत्येति चित्रावत्या अवेति ईक्षते चित्रम् एव भवति मध्यन्दिने अश्वम् अवेति घ्रापयति असौ वै आदित्यः इन्द्रः एषः प्रजापतिरिति प्रजापतिः प्राजापत्य प्राजापत्यः अश्वः तम् एव साक्षादिति साक्षात् रुध्नोति त्वाम् अग्ने वृषभम् चेकितानं पुनः युवानं जनयन् उपागामित्युपा आगाम् अस्तूरि नहाकारबच्चानि दिगारबच्चानि सन्तोषेण नः ब्रह्मणा समिति शिशाधिपशवः वै एते यत् इष्टकाः चित्यामिति चित्यां वृषभम् उपेति दधाति मिथुनम् एव अस्य तत् यज्ञे करोति प्रजननायेति प्रजननाय तस्मात् योचे योथैति योथे योथे ऋषभः संवत्सरस्येति संवत्सरस्य प्रतिमामिति प्रतिमां यां त्वा रात्रि उपासत इत्युपासते प्रजामिति प्रजां सुवीरामिति सुवीरां कृत्वा विश्वम् आयुः वीति अश्नवत् प्राजापत्यामिति प्राजापत्याम् एताम् उपेति दधाति इयं वा एषा एकाष्टकेत्येका अष्टकायत् एव एकाष्टकायामित्येका अष्टकायाम् अन्नं क्रियते तत् एव एतया अवेति रुन्धेते एषा वै प्रजापतेरिति प्रजापतेः कामदुघेति कामादुघादया एव यजमानः अमुस्मिन् लोके अग्निं दुहे येन देवाः ज्योतिषा ऊर्ध्वाः उदायन्निच्युत आयन् येन आदित्याः वसवः येन रुद्राः येन अङ्गिरसः महिमानम् आनसुः तेन येतु यजमानः स्वस्ति सुवर्गायेति सुमहागाय वै एषः लोकाय चीयते यत् अग्निः येन देवाः ज्योतिषा ऊर्ध्वाः उदायन्निच्युतो आयन् इति उक्ष्यं समिति इन्धे इष्टकाः एव एताः वेति धत्ते एवानस्पत्याः स्वर्गस्येति सुवहागस्य लोकस्य
समर्च्या इति समर्चे सतायुधाय इति सता आयुधाय सतवीर्याय इति सता वीर्याय सतोदय इति सता ओदय अभिमातशाह इत्यभिमाते साहे सतं यानाः शरदः अजितान् इन्द्रः नेषत् अदिति दुरितानीति दोहितानि विश्वा ये चत्वारः पथयः देवयाना इति देवयानाः अन्तरा द्यावा पृथिवी इति द्यावा पृथिवी मियन्ति इति मियन्ति तेषाम् यः अज्ञानिम् अजितिम् आवहादित्या आवहात् तस्मै नः देवाः परीति दत्ता इह सर्वे ग्रीष्मः हेमन्तः उत नः वसन्तः शरद् वर्षाः सुवितां नः अस्तु तेषाम् ऋतूनां शतशारदानामिति शतशारदानां निवात इति निवाते येषाम् अभये स्यामायितु वत्सरायेति दुवत्सराय परिवत्सरायेति परिवत्सराय संवत्सरायेति संवत्सराय बृहत् नमः तेषां वयं सुमतौ यज्ञियानां जोग अजिताः महदा श्यामा भद्रात् नः श्रेयः समिति अनैष्टा देवाः त्वया अवसेना समिति असीमहि त्वा सह नः मयो भूरिति मयः भूः पितो इति येति विशस्वास तोकाय तनुवे स्यो नः अज्ञानीः एताः वेति दधाति वै देवताः अपराजिता इत्यपराजिताः ताः एव प्रेति विशति न एव जीयते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् अधमासा इत्यर्थमासाः मासाः ऋतवः संवत्सर इति संवत्सरः ओषधीः पचन्ति अथा कस्मात् अन्याभ्यः देवताभ्यः आग्रयणं निरति उप्यते इति एताः हि तत् देवताः उदजयन्नित्यतो अजयन् यत् ऋतभ्य इत्यर्थोभ्यः निर्वपेदिति निवपेत् देवताभ्यः समदमिति समदं दद्यात् आग्रयणं निरुप्येति निवुप्या एताः आहुतिरित्याहुतिः जुहोति अर्थमासानित्यर्थमासान् एवमासान् ऋतून् संवत्सरमिति संवत्सरं प्रीणाति न देवताभ्यः समदमिति समदं दधाति भद्रात् नः श्रेयः समिति अनिष्टा देवाः इति आह हुताध्यायेति हुता अध्याया यजमानस्य अपराभावायेत्यपराभावाय इन्द्रस्य वज्रः असीवार्त्रघ्न इति वार्त्रघ्नः तनूपा इति तनूपाः नः प्रतिस्वस इति प्रतिस्वसहायः नः पुरस्तात् दक्षिणतः पश्चात् तरत इत्यतो तरतः अघायुरित्यघायुः अभिदासतीत्यभिदासति एतं सः अस्मानं रक्षतु एवासुरा इति देवा असुराः संयत्ता इति संयत्ताः आसन् ते असुराः दिग्भ्य इति दिग्भ्यः येति अबाधन्त तान् देवाः ईश्वा च वज्रेण च अवेति अनुदन्त यद् वज्रणीः उपदधाति इत्युपदधाति ईश्वा च एव तद् वज्रेण च यजमानः भ्रातृव्यान् अवेति नुदते दीक्षो
न प्रथमं मनस्तत्त्वाजातपिता धियाः अग्नेज्योतिरेण चाया पृथिव्या अद्या भारते युक्तेन मनाथ वयं देवस्य तपितः स्वर्गे जातसत्या युक्ता जातपिता देवान् स्वर्गजतो धिया दिवं प्रगज्योतिकरिष्यतस्यापिता प्रसोपादितान् जते मनावत युञ्जते धियो विप्रा विप्रस्य प्रगतो विवश्चिताः विहोत्रा तथैव युनाविधेकजन्मयि देवस्यातपितुः परिष्ठतिः जेवां ब्रह्मा पूर्व्यं नमो विश्लोकाय तपत्ते वसूरेः शृण्वन्त विश्वे अमृतस्य पुत्रा आये धामान् दिव्यानि तस्तुः यस्य प्रयाणमन्वन्नयुद्धयद्देवा देवस्य महिमा नमोजस यः पार्थिवानिविममेतयेतदोरजाग्रसदेवस्य पितामहित्वना देवासपितप्रसोपयज्ञं प्रसोपयज्ञपातिं भगाय दिव्यो गन्धर्वकेतपोकेतन्न पुनादवाचस्पतर्वाचन्न स्वदतो इमन्नो देवतपितर्यज्ञं प्रणाय देवां व्यग्गसखविदग्गतत्राजितं धनजितग्गस्वर्जितं यजास्तमग्गसमद्धयगायत्रेणारथन्धरं प्रगद्गायत्र वर्तने स्वाहा देवस्य त्वादवेदप्रदवेश्चोर्बाहुभ्यां पोष्टात्ताभ्याम् आददे गायत्रेण छन्ददाङ्गरत्वत्प्रदव्या तदत्तादग्निं पोरेष्यामङ्गरस्वदाभारा त्रयष्टभेनच्छन्ददाङ्गरस्वते अभ्रेरसिनार्यासित्वया वयमग्निङ्गसाखमकणितुं तदस्ताजगतेन छन्ददाङ्गरस्वते अस्ताधजातपिता बिभ्रतभृग्हिरण्यये अग्नेज्योतिरेण चाया पृथिव्याद्या भारदानट्टवेन छन्ददाङ्गरस्वते प्रदोर्तं वाजन्नाद्रावरेट्टामनो संवतं दिवि ते जन्मा परममन्तरिक्षेतवनाभिपृथिव्यामधियो निरुधे जाथाङ्गरातापं जपमत्वन्यामे वृषन्वधु अग्निं वरन्तमत्मयं योगे योगे तवत्तारं वाजे वाजे अवामहे सखाजयन्द्रामोदये प्रतोर्वन्यक्यावक्रामुनदत्ते रुद्रजगानापत्यं मयो भूरेः उर्वन्तरिक्षं वेगस्तोत्तिको ज्योतिरभायानकृण्वन् पोट्टादयुजातः पृथिव्या ददत्तादग्निं पोरेष्यामङ्गरत्वदाभारा अग्निं पोरेष्यामङ्गरत्वदच्छमोऽग्निं पोरेष्यामङ्गरत्वद्भारिष्यामः अन्वग्निरुडतामग्रामग्यतन्वः निप्रथमो जातवेदाः अनुसूर्यस्य पुरुद्राजारत्पेरणोद्यापा पृथिवी आतातन्थ आगत्य वाञ्चध्वानग् सर्वामृतोऽभिदोनुते अग्निङ्गदत्ते महदचक्षुरानते केडते आक्रम्य वाजन् पृथिवीमग्निमज्जरुजात्वम् भूमेरवत्त्वाजानो बृहयतः कनेमतं वयं जोस्ते पृष्ठं पृथिवे तदत्तामात्मान्तरिक्षग्गसमुद्रो योनिः विज्ञाय चक्षुषात्मप्रतिष्ठप्रतन्यतः उत्क्राममहते तोभागायात्मादात्तानाद्रविणोदावाजिन्न वयग्गस्यामतमतो पृथिव्याग्निं कणन्तौपत्ते अस्याः उदक्रमेन्द्रविणोदावाज्जर्वाकच्चलोकग्गजकृतं पृथिव्यां ततः मधुप्रदेकमग्निङ्गसोर्घाणाधिनाकामुत्तमम् आत्वाजकर्मिमनादागतेन प्रदक्षियन्तं भुवानानि विश्वा कृतं ते रत्तावजाता प्रकन्दं वजट्टमन्नैरपदं धृतानम् आविश्वदप्रत्यं जघर्म रक्षतामनाथादज्जोषेत मर्यश्रेत्वगजप्नो अग्निर्नाभिमसेदन्वाजपुराणः परिवाजपतिकविरग्निर्हव्यान्यक्रमेद तथद्रद्राणि दाधुषे परित्वाग्नेपुरं वयं विप्रगतगस्य धीमहि षद्वर्णं दिवे देवेभेत्तारं बङ्गुरावतां तमग्नेद्यभित्तमाचक्षणित्तमद्वत्तमत्पानत्परे तं वनेभ्यत्तमोषादेभ्यत्तं ऋणान् प्रपते जायते तुतिः
देवश्चत्वादभितुप्रातवेच्चरार्बाहुभ्यां पोट्टाभ्यां पृथिव्या तदत्तादग्निं पोरेक्षामङ्गलत्वत्खानामि ज्योतिष्पन्दं त्वाग्ने सुप्रदेकमजत्रेण भानुनादीद्यातं शिवं प्रजाभ्यो हिग्गदन्तं पृथिव्या तदत्तादग्निं पोरेक्षामङ्गलत्वत्खानामः अपां पृष्ठमादयोनेरग्न्यामुद्रमपि तः पिण्वमानं वर्धमानो महावाजपुष्कारे दिवो मात्राजापरिम्ना प्रातत्वा सर्मादत्तो वर्मादत्तोच्छद्रे बगुले बुभे वजत्वते संवादतां पदमग्निं पोरेट्यं संवादताग्निर्विदा समेचे उराधात्मना अग्निमन्तर्भारिष्यन्ते ज्योतिष्पन्दमजस्रमित पुरेट्योदविश्वभाराथर्वात्वा प्रथमो निरामन्तदग्ने त्वामग्ने पुष्कारा तद्यथर्वा निरामन्तत मूर्ध्नो विश्वस्य वागतः तमुत्वा दध्यङ्गजपुत्र एधे अथर्वणः रुद्रहणं पुरन्दरं तमुत्वा पाथ्य वृषाथमेधे दस्युहन्तमं धनञ्जयग्रणे रणे सीताहोतश्चवो लोके जे गत्वान्ततया यज्ञगतो गतश्चयोनौ देवाभिर्देवान्नभिषायजात्यग्ने प्रगत्यजामाने वयोदाः निहोता ओदृढदाने विदानत्वेषोधि दिवाददसुदक्षाः अदब्धव्रतप्रमदर्वजट्टसहस्रं भरद्युते जग्वो अग्निः सग्गसेदस्वमहाशोचस्वदेववीतामः विधुवमग्ने अरुषं यद्दजप्रादत्तदरशतम् अपो देवीरुपासजमधुमदेरयक्ष्माय प्रजाभ्याः तासामात्तारादुज्येतामोषादयस्व विप्पलाः सन्ते वायुर्मादरिद्वादधादोत्ताराय हृदायं यद्विगत्तं यो देवानां चराति प्राणते नकस्मै देवपडालत्तुभ्यं सुजातो ज्योतिरातकधर्मवरोतमाता तत्स्वाः पादो अग्ने विश्वरो भग्गसंव्याजस्व विभावतो उदो दट्टसोद्धरावाणो देव्या धिया दृजयजापाता बृहतो सक्वनराग्ने जातुसत्तभिः ऊर्ध्वोषणा उदये दुष्टा देवो न दाविता ऊर्ध्वो वाजत्तरेताय सञ्जपर्वाहद्भिर्विक्वयामः अजातो गर्भो जिरोदस्योरग्निर्चारुर्भृतवोषादेशो क्षेत्रस्य परितमाग्गचक्तोन्प्रमातृभ्यो अधिकनिगदद्गाः चिरभावभाज्यर्वन्न प्रेतर्भावषटतत्त्वमग्ने पुरेरवाहनः शिवो भावप्रजाभ्यो मानोषेभ्यस्तमङ्गिरः माद्याभापृथिवी अभिशोचेन्मान्तरिक्षं मावनत्पदेन् वैदो वाजे कनकधन्नानादद्रादापत्पत्वा वरन्नग्निं पोरेट्यं मापाद्यायो न पुरा वृषाग्निं वृषाणं परङ्गपाङ्गर्भग्गसमुद्रियम् आज्ञाजाहिवेतज कृतज्ञ सत्यमग्निं पोरेट्यामङ्गलस्वद्भारामः ओषादय प्रदेमोदध्वमग्निमेतज्ञ शिवमाजन्तामभ्यद्राजुष्माः वेत्यन् विश्वानेरामेवानिषेदन्न अपादुर्मतिञ्जाहि ओषादय प्रदेगभ्रेतपुष्पावते शिविप्पलाः अयं वो गर्भारुत्वय प्रत्नङ्गतस्तमासादते विपाजात पृथुनाथोजानो बाधश्चो अमीवाः सुशर्माणो बृगदर्मानज्यामग्नेरहग्गसुगवस्य प्रणीतौ आपोहिष्टामाजोपवस्थाना ऊर्जेदधन महेरणाय चक्षसे ओवशिवतामोरदत्तज्जापादयते गणाः वृषतिरेव मातराः तस्मारङ्गमामवो यज्जक्षया आयजन्वाथ आपो जनयाता जनः मित्रसङ्गसज्जा पृथिवीं भूमिं ज्योतिषातः सुजातं जातवेदसमयक्ष्मायत्वा सग्गसृजामि प्रजाभ्याः रुद्राः सग्गसज्जा पृथिवीं भृगज्योतिषमेधिरे तेषां भानुपदत्वयच्चक्रो देवेषु रोचते सग्गदट्टां वशोभे रुद्रयद्धीरये कर्मण्यामृतम् अस्ताभ्यां हृद्वें गत्वा तेने बाले क्रोणोततां शने बाले तोकवर्तादोकरेरास्तोपस साधुभ्यामुदते मक्षोकां ददतुस्ताजोः कां क्रोणोतशक्त्या बाहुभ्यामुदे धिया
माता पुत्रं यदोपत्ते साग्निं पेवत्वगर्भा मकर्तचरोजपथावत्त्वा कण्वन्दगायत्रेमच्छन्दादाङ्गरस्त्वध्रुवाते पृथिव्यासे धारयामज प्रजाङ्गराजत्पोषं गौपत्यग्गसवेर्यग्ग सजातान्यजमानाय रुद्रात्वा कण्वन्तत्रयट्टोभयमच्छन्दादाङ्गरस्त्वध्रुवात्सन्तरिक्रमते धारयामज प्रजाङ्गराजत्पोषं गौपत्यग्गसवेर्यग्ग सजातान्यजमानाय आदित्यात्वा कण्वन्तजागादयनच्छन्दादाङ्गरस्त्वध्रुवादित्यौराजे धारयामज प्रजाङ्गराजत्पोषं गौपत्यग्गसवेर्यग्ग सजातान्यजमानाय विश्वत्वा देवा वैत्वा नरा कण्वन्तानुष्टभेणच्छन्दादाङ्गरस्त्वध्रुवादितिशोऽसि धारयामज प्रजाङ्गराजत्पोषं गौपत्यग्गसवेर्यग्ग सजातान्यजमानाय आदित्यैरास्त्रासदे दृष्टेऽभिलं गृह्णातो कृत्वा यदा महेन्द्रां मृण्मये योने मन्नय श्रेयोवतीय आयत्सम्भूतं चित्रखेदप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानागपक्षस्तपन्नभितपन्ने रोचनो रोचमानः शोभनः शोभमानः कल्याणः
श्री पद्मावती देव्यै नमः। ॐ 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 श्री पद्मावती
असावस्ताधूपजन्तु गायत्रेणच्छन्दासाङ्गरस्वद्रुद्रास्त्वाधूपजन्तु त्रयष्टोभेनच्छन्दासाङ्गरस्वत् आदित्यास्त्वाधूपजन्तु जागतेनच्छन्दासाङ्गरस्वद्विश्वे अत्वा देवा वैश्वानरा धूपजन्तानुट्टपेनच्छन्दासाङ्गरस्वत् इन्द्रस्ताधूपजत वरुणस्ताधूपजत विष्णुस्ताधूपजतो अदेदट्वा देवी विश्वते अव्यावति पृथिव्या ददत्ते अङ्गरस्वत्खानत्ववट देवानान्द्वापत्रे अर्देवेर्विश्वते अव्यापतेः पृथिव्या ददस्थे अङ्गरस्वद्धादतुखे धिषणास्त्वा देवेर्विश्वते अव्यापतेः पृथिव्या ददस्थे अङ्गरस्वदभिन्दतामुखे परोत्रेष्ट्वा देवेर्विश्वते अव्यापतेः पृथिव्या ददस्थे अङ्गरस्वच्छापजन्तोके नात्वा देवेर्विश्वते अव्यापतेः पृथिव्या ददस्थे अङ्गरस्वत्पाछन्दोके जनाजत्वाच्छिन्नपत्रा देवेर्विश्वते अव्यापतेः पृथिव्या ददस्थे अङ्गरस्वत्पाछन्दोके मित्रस्याचरिषणे ततोपो देवस्यादानसि जुम्नं चत्रस्रावस्तमम् देवत्वादभितोद्वापतु सुपानिस्वङ्गुरिस्सो बागुरसदत्या अव्याथमाना पृथिव्यामासादिश आप्रेणा ॐ पूर्णाहुतिमुत्तमाञ्जहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रददे नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुभद्रै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा श्रीपद्मावती देव्यै नमः। ॐ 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 श्रीपद्मावती देव्यै नमः। ॐ
श्रीपद्मावती देव्यै नमः। ॐ श्रीपद्मावती देव्यै नमः। ॐ श्रीपद्मावती देव्यै नमः। ॐ श्रीपद्मावती देव्यै नमः। ॐ श्रीपद्मावती देव्यै नमः।